सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं नान्गावद् स्कन्दम् अथ एकोनविंशोऽध्यायः। मैत्रेयो उवाच अतादीक्षतराजा तु हयमेदशतेन सह ब्रह्मावर्ते मनोः क्षेत्रे यत्र प्राची सरस्वती तदभिप्रेत्य भगवान् कर्मातिशयमात्मनः शतक्रतुर्न ममृषे पृतोर्यज्ञमहोत्सवं यत्र यज्ञपतिः साक्षात् भगवान् हरिरीश्वरः अन्वभूयत सर्वात्मा सर्वलोकगुरुः प्रभुः अन्वितो ब्रह्म सर्वाभ्यां लोकपालैः सहानुगैः उपगीयमानो गन्धर्वैः मुनिभिश्चाप्सरोगणैः सिद्धा विद्याधरा दैत्या दानवागुह्यकादयः सुनन्दनन्दप्रमुखाः पार्षदप्रवरा हरेः कपिलो नारदो दत्तो योगेशाः सनकादयः तमन्वीयुर्भागवताः ये च तत्सेवनोत्सुकाः यत्र धर्मदुगा भूमिः सर्वकामदुगा सती दोग्धि स्माभिप्सितानर्तान् यजमानस्य भारत ऊहुः सर्वरसान्नद्यः क्षीरदध्यन्न घोरसान् तरवो भूरिवर्ष्मानः प्रासूयन्तमधुच्युतः सिन्धवो रत्ननिकरान् गिरयोन्नं चतुर्विधम् उपायनम् उपाजहृः सर्वे लोकाः सपालकाः इति चादोक्षजेशस्य पृतोस्तु परमोदयम् असूयन् भगवान् निद्रः प्रतिघातमचीकरत् चरमेनाश्वमेधेन यजमाने यजुष्पतिं वैन्ये यज्ञपशुं स्पर्धन् अपोवाहतिरोहितः तमत्रिर्भगवान् ऐक्षत् त्वरमानं विहाय सा आमुक्तम् इव पाखण्डं यो धर्मे धर्मविभ्रमः अत्रिनाचोदितो हन्तुं पृथुपुत्रो महारथः अन्वधावत संक्रुद्धः तिष्ठ तिष्ठेति चाब्रवीत् तं तादृशाकृतिं वीक्ष्य मेने धर्मं शरीरिणं जटिलं भस्मनाच्छन्नं तस्मै भानं न मुञ्चति वधान्निवृत्तं तं भूयो हन्तवे अत्रिरचोदयत् जहि यज्ञहनं तात महेन्द्रं विबुधाधमम् एवं वैन्यसुतः प्रोक्तः त्वरमानं विहाय सा अन्वद्रवधाभिगृद्धो रावणं क्रुद्धराडिव सोऽश्वं रूपं च तद्दित्वा तस्मान्तर्हितस्वराट् वीरः स्वपशुमाधाय पितुर्यज्ञम् उपेयिवान् तत्तस्य चाद्भुतं कर्म विचक्ष्य परमर्षयः नामधेयं ददुस्तस्मै विजिताश्व इति प्रभो उपसृज्य तमस्तीव्रं जहाराश्वं पुनर्हरिः चशालयूपतश्चन्नो हिरण्यरशनं विभुः अत्रिसन्दर्शयामास त्वरमानं विहाय सा कपालखड्वाङ्गधरं वीरो नैनम् अबाधत अत्रिनाचोदितस्तस्मै सन्दधे विशिकं वृषा सोऽश्वं रूपं च तद्धित्वा तस्तावन्तर्हितस्वराट् वीरश्चाश्वमुपादाय पितृयज्ञम् अताव्रजत्
तदवध्यं हरेरूपं जगृहुर्ज्ञानदुर्बलाः यानि रूपाणि जगृहे इन्द्रो हयजिहीर्षया तानि पापस्य खण्डानि लिङ्गं खण्डमिहोच्यते एवमिन्द्रे हरत्यश्वं वैन्ययज्ञजिगांसया तद्गृहीतविसृष्टेषु पाखण्डेषु मधिर्नृणां धर्म इत्युपधर्मेषु नग्नरक्तपटादिषु प्रायेण सज्जते भ्रान्त्या पेशलेषु च वाग्मिषु तदाभिज्ञाय भगवान् पृथुपराक्रमः इन्द्राय कुपितो भानम् आदत्तोऽत्यतकार्मुकः तमृद्विजशक्रवधाभिसन्धितं विचक्ष्य दुष्प्रेक्ष्यमसह्यरंहसं निवारयामासुरगो महामते न युज्यते त्राण्यवदः प्रचोदितात् वयं मरुत्मन्तमिहार्तनाशनं ह्वयामहे त्वच्छ्रवसाः तद्विषम् अयातयोमोपहवैरनन्तरं प्रसह्य राजञ्जुहवाम ते हितम् इत्यामन्त्र्य क्रतुपतिं विदुरास्यार्द्विजोरुषा सृगस्ताञ्जुह्वतोऽभ्येत्य स्वयंभूः प्रत्यषेधत न वध्यो भवताम् इन्द्रो यद्यज्ञो बहवत्तनुः यं जिघांसत यज्ञेन यस्येष्टास्तनवः सुराः तदिदं पश्यत महद् धर्मव्यतिकरं द्विजाः इन्द्रेणानुष्ठितं राज्ञः कर्मैतद्विजिगांसताम् पृथुकीर्तेः पृतोर्भूयात् तर्ह्येको न शतक्रतुः अलं ते क्रतुभिः स्विष्टैः यद्भवान् मोक्षधर्मवित् नैवात्मने महेन्द्राय रोषमाहर्तुमर्हसि उभावपि भद्रं ते उत्तमश्लोकविग्रहौ मास्मिन् महाराज कृता स्म चिन्तां निशामयास्मद्वचाद्धृतात्मा यध्यायतो दैवहतं नु कर्तुं मनोतिरुष्टं विशते तमोन्धं क्रतुर्विरमतां येष देवेषु धुरवग्रहः धर्मव्यतिकरो यत्र पाखण्डैरिन्द्रनिर्मितैः येभिरिन्द्रोपसंसृष्टैः पाखण्डैर्हारिभिर्जनं ह्रियमाणं विचक्ष्वैनं यस्ते यज्ञदृगश्वमुट् भवान् परित्रातुम् इहावतीर्णो धर्मं जनानां समयानुरूपं वीणापचाराधवलुप्तमध्य तद्देहतो विष्णुकलासि वैन्य सत्वं विमृश्यास्य भवं प्रजापते संकल्पनं विश्वसृजां पिपीप्रुहि ऐन्द्रीं च मायाम् उपधर्ममातरं प्रचण्डपाखण्डपथं प्रभोजहि मैत्रेयोवाच इत्थं स लोकगुरुणा समादिष्टो विशाम्पतिः तथा च कृत्वा वात्सल्यं मघोनापि च सन्दधे कृतावभृतस्नानाय पृतवे भूरि कर्मणे वरान् ददुस्ते वरदा ये तद्बर्हिषि तर्पिताः विप्राः सत्याशिषस्तुष्टाः श्रद्धया लब्धदक्षिणाः आशिषो युयुजुः क्षत्रः आदिराजाय सत्कृताः त्वया हूता महाबाहो सर्व एव समागताः पूजिता दानमानाभ्यां पितृदेवर्षिमानवाः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुविजये
एकोनविंशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।